कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost. कर्तवीर्यर्जुनो नाम राजबाहुं सहस्रवान् तस्य स्मरणमात्रेण by thinking of you तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते. गतं नष्टं what has been lost will be found again. People have lost.